अत्र श्रूयते वा? अत्र मयूराः नृत्यन्ति, मयूराः सम्यक् नृत्यं कुर्वन्ति अत्र गृहात् पुरतः। जनाः पुरतः नास्ति, तदा पक्षिणः सर्वे पक्षिणः आगच्छति इति मन्ये। आनन्दम् अनुभवन्ति, आनन्देन नृत्यन्ति। यथापि वर्षा न भवति तथापि मयूराः आनन्देन भयं विना आगच्छति। यथापि मास्तु, यद्यपि इति मम मनसि अस्ति, यद्यपि वर्षा नास्ति तथापि बहिः कोऽपि मनुष्याः न सन्ति, अतः नृत्यमपि करोति वा? नृत्यम् इत्युक्ते तत्र तेषां feathers इति तेषां they expand their plume, तथैव then they turn around, they dance like this. एवं गच्छन्ति, एवं अनन्तरम् एवं कृत्वा particular way of doing. यदि भवान् शक्नोति चेत् कृपया मुद्रणं करोतु। करोमि, धन्यवादः। प्रयत्नं करोमि। ॐ वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमस्कार। अस्तु, पूर्वं भवन्तः अनेकान् पाठान् पठितवन्तः। गत प्रायः मासद्वये हयवद् महोदय सम्यक् पाठितवान् इति भवन्तः उक्तवन्तः। विधिलिङ्ग्, मुख्यतः विधिलिङ्ग् पाठः भवद्भिः ज्ञातं, भवद्भिः अभ्यासान् अपि कृतम् इति अहं ज्ञातवान्। अद्य नूतनः पाठः विसर्गसन्धि। सन्धिविषये पूर्वम् अस्माभिः स्वरसन्धिः इति अस्माभिः कृतं। श्रूयते खलु? स्वरसन्धिः इति। तत्र स्वरसन्धिः के इदानीं वक्तुं शक्नुवन्ति वा? सवर्णदीर्घसन्धि, गुणसन्धि, वृद्धिसन्धिः, यण् सन्धिः, वान्तादेश सन्धि, पूर्वरूपसन्धि। तत्र अयवायावः सन्धि, पूर्वरूपसन्धि सम्यक्। एते तत्र एते सर्वे तत्र स्वरसन्धिः इति अस्माभिः पठितं सम्यक्। इदानीं विसर्गसन्धिः, तत्रापि प्रसङ्गः कः?
When does Visarga Sandhi occur? When can it occur? Yatra प्रथमस्य शब्दस्य अन्ते विसर्गः अस्ति यथा रामः गच्छति इति प्रथमस्य शब्दस्य अन्ते विसर्गः अस्ति अनन्तरम् अन्यः शब्दः अपि संहितायां दृश्यते संहिता अस्ति शब्दद्वयम् अस्ति तयोः मध्ये संहिता अस्ति संहिता इत्युक्ते किं संहिता इत्युक्ते किम् योजक अत्यन्तं सामीप्यं अत्यन्तं सामीप्यम् अतः समीपे शब्दद्वयं द्वौ शब्दौ तिष्ठतः तथा सन्धिकार्यं तत्र भवितुं शक्नोति भवितुम् अर्हति तत्र रामः गच्छति इति रामः पठति मुनिः उपदिशति इत्यादि भवन्तः वयम् अनेकानि वाक्यानि दृष्टवन्तः किन्तु इदानीं सन्धि तत्र कथं भवति कति विधानि सन्ति इति पश्यामः अद्य अस्तु इदानीं मम सङ्गणकचित्रं दृश्यते वा दृश्यते अस्तु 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 अत्र यथा उक्तं विसर्गः अस्ति विसर्गस्य पूर्वं पूर्ववर्णः इति विसर्गस्य परः परवर्णः इति विसर्गस्य अनन्तरं परवर्णः इति पूर्ववर्णः परवर्णः यथा अत्र पश्यतु प्रथमं वयम् अत्र उकारादेशसन्धिः इति पश्यामः शिवोऽहम् इति भवन्तः जानन्ति शिवोऽहं कुतः श्रुतं कुत्र श्रुतं शिवोऽहम् इति आदिशङ्कराचार्यायाः निर्वाणषट्के तत्र अस्माभिः श्रुतम् मनोबुद्ध्यहंकार चित्तानि नाहं श्रोत्रजिह्वे न च प्राणनेत्रे इत्यादि चिदानंदरूप शिवोऽहं तत्र पश्यतु शिवः अहं शिवः अहम् इति तत्र अस्ति वकारः अकारः विसर्गः अनन्तरम् अकारः तत्र विसर्गस्य पूर्ववर्णः कः अकारः परवर्णः अपि अकारः यदि पूर्ववर्णः अकारः परवर्णः अकारः तर्हि किं भवति इति तत्र एवं परिवर्तनं भवति तत्र पश्यतु एवं कुर्मः
तत्र विसर्गस्य उकारादेशः भवति। उकारादेशः उकारादेशः आदेशः इति जानन्ति खलु भवन्तः? आदेशः which replaces हाँ? which replaces which replaces यस्मिन् स्थाने ताने स्थाने नूतनः वर्णः आदिश्यते सः आदेशः इति उच्यते। आदेशः विसर्गस्य स्थाने उकारः भवति। इदानीं किं करणीयम्? a plus o उकारस्य मेलने किं भवति? guna happens गुणसन्धिः गुणसन्धिः भवति ओकारः अनन्तरम् अहम् शिव ओ अहम् अनन्तरं अन्यम् एकं पूर्वरूपम् पूर्वरूपसन्धिः। अत्र किं गुणसन्धिः? गुणसन्धिद्वारा अकार उकारयोः मेलने ओकारः भवति। अनन्तरं पूर्वरूपसन्धिः। शिवो अहम्। तत्र अकारस्य ओकारस्य स्थाने किं भवति? अकार ओकारयोः स्थाने पूर्वरूपमेव। अतः पूर्वरूपम् अकारस्य लोपः भवति। तत्र पूर्वरूपसन्धिः। अतः अन्तिमरूपम् एवं भवति शिवोऽहम् इति। अत्र किम्? अत्र उकारादेशः। गुणसन्धिः तु जानीमः वयं, पूर्वरूपसन्धिः जानीमः। उकारादेशः इति तत्र विशेषः अस्ति। यत्र अकारः विसर्गस्य पूर्ववर्णः यत्र अकारः विसर्गस्य पूर्ववर्णः पुनः अन्यः अकारः विसर्गस्य परवर्णः भवति, तदा एवं भवति। विसर्गस्य स्थाने उकारादेशः भवति। अनन्तरं गुणसन्धिना अकारयोः मेलने ओकारः भवति। अनन्तरं पूर्वसन्धिना ओकारयोः स्थाने ओकारः पूर्वरूपः ओकारः आदेशः भवति। अतः शिवोऽहम् इति। शिवोऽहम्। अत्र आधुनिक लिप्याम् एवं लिखन्ति। अत्र अवग्रहः इति एकः चिह्नम् अस्ति। अवग्रहः इति। तत्र तस्य चिह्नस्य प्रयोजनं किम्? प्रयोजनम् एवमेव। चिह्नम् अस्मान् बोधयति। तत्र अकारः आसीत्, तत्र एकः अकारः आसीत्, इदानीं नास्ति। तत्र एकः अकारः आसीत्, इदानीं नास्ति इति बोधयति चिह्नम्। अतः एवमपि लिखितुं शक्नुमः। शिवोऽहम् इति लिखितुं शक्नुमः। शिवोऽहम् इति
अवग्रहेण सह अपि लिखितुं शक्नुमः। अवगतं वा तत्र? शिवः अहं शिवोऽहम्। शिवोऽहम् अवग्रह विना शुद्धम् अस्ति। आम्, अवग्रह विना एव अस्ति तत्र, किन्तु अस्माकं सरलबोधनार्थं शिवोऽहम् इति तत्र अवग्रहेण सह लिखन्ति। पुस्तकेषु अपि एषः इदानीं प्रसिद्धः अस्ति। अस्तु, अत्र पश्यामः। एवमेव पूर्ववर्णः अकारः, परवर्णः अकारः, मध्ये विसर्गः अस्ति। तत्र विसर्गस्य स्थाने उकारः भवति, अनन्तरम् अन्तिमरूपे ओकारः भवति। ओकारः भवति, अकारस्य लोपः अपि भवति, अतः शिवोऽहम् इति अन्तिमरूपम् अस्ति। अत्र उकारः इत्यादि लिखितं नास्ति, सरलतया लिखितः अस्ति अत्र। एवमेव नमोस्तु, नमः, नमः अस्तु, नमः अस्तुते, नमः अस्तुते। Let salutations be to you, unto you. अत्र कथं प्रक्रिया किम्? अत्र विसर्ग सन्धि प्रक्रिया किम्? नकारः मकारः सजीव महोदय। नकारः मकारः अकारः नकारः मकारः मकारः अकारः अकारः नकारः अकारः मकारः नकारः मक ओ I'm sorry नकारः अकारः मकारः अकारः विसर्गः अकारः विसर्गः अकारः स्तु सम्यक्। विसर्गस्य स्थाने उकारः भवति भविष्यति आदेशः भवति। विसर्गस्य स्थाने उकारः आदेशः भवति। आदेशः भवति। उकारः आदेशः, उकारः। सम्यक्। अस्तु, उकारादेश। अतः परं उकारादेशः, अतः परं गुणसन्धि द्वारा अकारः उकारः मेलने ओकारः भवति। ओकारः आदेशः, आदेशः ओकारादेशः। ततः परं अनन्तरं ओकारः अकारः मेलने पूर्वरूपसन्धि द्वारा अवग्रहः आगच्छति तत्र। अत्र पूर्वरूपसन्धि द्वारा ओकार अकारः स्थाने, अकारयोः स्थाने ओकारः आदेशः भवति। ओकारः आदेशः भवति। अवग्रहः अपि स्थापितुं द्वयोः अक्षरयोः स्थाने एकादेशः। अत्र एकादेशः इति एकादेशः, अत्रापि एकादेशः एव। कार उकारयोः स्थाने ओकारः भवति, अत्रापि एकादेशः, पूर्वरूपः एकादेशः। पूर्वरूपसन्धि। नमोस्तु ते अथवा अवग्रहेण सह।
अस्ति ते अवगतं वा? आम् सम्यक्। अत्र किं सन्देहः नाम उकारादेशसन्धिः इति अपि तस्मिन् स्तरे अस्ति उकारादेशः। तत्र प्रथमः शिवोऽहं सन्धिः इति। मम गुरुः मिचिका महोदय आश्रमे शिवोऽहं सन्धिः इति ते उक्तवत्यः, ताः उक्तवत्यः। शिवोऽहं सन्धिः इत्यपि वक्तुं शक्नुमः। अनन्तरं पश्यतु अत्र अनन्तरं नमो नमः सन्धिः इत्यपि अस्ति। नमो नमः, नमो नमः इति श्रुतं वा? नमो नमः, नमस्कारः इति। तत्रापि यत्र यत्र पूर्ववर्णः अकारः, परवर्णः मृदु व्यञ्जनः, व्यञ्जनम्, मृदु व्यञ्जनम्। मृदु व्यञ्जनम् इत्युक्ते किम्? Soft consonant. Soft Soft consonant. Soft consonant. के ते मृदु व्यञ्जनानि कानि? न्यामाङ् न्यामाङ् न्यामाण नाम fifth of fifth न्यायना नाम पंचमवर्णः वर्गे क ख ग घ ङ वर्गे पंचमवर्णः इति। अन्यानि उत्तराणि सन्ति वा? हैवर्द् महोदय। तृतीय चतुर्थः पंचमः वर्गीय व्यञ्जनानि, तेषु तृतीय चतुर्थः पंचमः व्यञ्जनं मृदु व्यञ्जनं। तृतीयं चतुर्थं पंचमः च यथा क ग च न दृश्यते महोदय भवतः। न दृश्यते, क्षम्यतां अस्तु अस्तु। क ख ग घ ङ प्रथमः, अत्र कवर्गे प्रथमः, द्वितीयः, तृतीयः आरभ्य पञ्च पर्यन्तं मृदुव्यञ्जनानि सन्ति। एवमेव च च ज ज ञ च च ज ज ञ। एवं सर्वे, एवं एते सर्वे मृदुव्यञ्जनानि। अनन्तरम् अत्रापि य इति अस्ति। अनन्तरं ट ठ ठ ड ढ ण। रेफापि। अनन्तरं किम्? तथ द न तथ दधन तथ न
वकार नकार सकार अनन्तरं प फ भ भ म ल ल एते सर्वे मृदुव्यञ्जनानि पश्यन्तु अत्र Oh, it is wo. Last one is wo. क्षम्यतां क्षम्यताम् अत्र ल व यार लव क्षम्यतां यार लव पश्यन्तु अत्र मृदुव्यञ्जनानि ग घ ज्ञ ज झ इत्यादि ब भ म य र ल व एते सर्वे अत्र हकारः अपि अस्ति हकारः अपि मृदुव्यञ्जनमेव एते सर्वे कति सन्ति कति मृदुव्यञ्जनानि 29 20. नवदश no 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 नवदश 19 नवदश नवदश वा विंशति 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 अत्र हकारः अपि अस्ति हकारः अस्ति okay soft consonant हकारः एते सर्वे अकार विंशतिः मृदुव्यञ्जनानि सन्ति सम्यक् यदि पूर्ववर्णः अकारः परवर्णः मृदुव्यञ्जनमस्ति तर्हि किं भवति तर्हि किं नमः नमः सर्गः अनन्तरं किं नकारः नकारः अस्ति अत्र किं प्रसङ्गः कः पूर्ववर्णः किम् अकारः परवर्णः नकारः नकारः मृदुव्यञ्जनं वा मृदुव्यञ्जनं मृदु एव अस्तु तत्र मकारः अकारः पूर्ववत् विसर्गस्य स्थाने उकाराः पूर्ववत् उकारादेशः पूर्ववत् यथा पूर्वं दृष्टम् उकारादेशः अनन्तरं किं गुणसन्धि गुणसन्धिः नमो नमः नमो नमः इति अन्तिमरूपमस्ति नमः नमः नमो नमः आदेशेन नमो नमः इति भवति महोदय एकः प्रश्नः अत्र पूर्व शिवोऽहं तत्र एकेन शब्देन लिखितमासीत् परन्तु अत्र नमो नमः एकेन शब्देन लेखितुं शक्नुमः वा अथवा शब्दद्वयेन एव शब्दद्वयम् अत्र शब्दद्वयं किमर्थं शब्दद्वयं
शब्द नकारस्य मध्ये सन्धिः नास्ति। पूर्वरूपसन्धिविकल्पः नास्ति। ओकारस्य नकारस्य मध्ये सन्धिः नास्ति। सन्धिः नास्ति तत्र सन्धिद्वयम् अस्ति तत्र शिवः अहं प्रथमं गुणसन्धिः अनन्तरं पूर्वरूपसन्धिः अतः तत्र एकेन शब्देन अन्तिमरूपे एकः शब्दः एव अस्ति अत्र शब्दद्वयं तत्र अत्र शब्दद्वयं नमो नमः इति अस्तु उत्तमः अस्तु इदानीं पश्यामः अस्तु उकारादेशसन्धिः सिंहावलोकनमेव akarat when visarga preceded by akaraha and followed by akaraha shivoham aham akaraha athava mridivanjanam it is replaced by ukaraha akarat parasya visargasya ukaradeshah bhavati kada ukaradeshah bhavati akare pare va mridu vyanjane pare. Mridu vyanjane pare. It's a technical way of saying. Mridu vyanjane pare means mridu vyanjanam param bhavati chet. Akaraha paraha bhavati chet. That is the way to read it. The short form. Akare pare. When akara follows. Mridu vyanjane pare. When mridu vyanjana follows. Soft consonant follows. अनन्तरं किं भवति ततः गुणसन्धिः भवति अकारस्य उकारयोः अकार उकारयोः मेलने अनन्तरं परतः अकारः अस्ति चेत् पूर्वरूपसन्धिः अपि भवति if the letter following visarga happens to be hraswa akara अनन्तरं पूर्वसन्धिरूपं भवति अकारः रामः अपि विसर्गस्य उकारादेशः भवति अनन्तरम् अकार उकारयोः मध्ये गुणसन्धिः रामो अपि अनन्तरं पूर्वरूपसन्धिः ओकारस्य अकारयोः मध्ये पूर्वरूपसन्धिः रामोपि अवगतं किल Nothing new here, same thing, whatever we did there. Anantaram, अत्र पश्यतु मृदुव्यञ्जनं बालः गच्छति पूर्ववर्णः अकारः परवर्णः मृदुव्यञ्जनं गकारः विसर्गस्य उकारादेशः भवति अकार उकारयोः गुणसन्धिः भवति बालो गच्छति अत्र द्वौ शब्दौ वर्तते बालो इति प्रथमः शब्दः गच्छति इति द्वितीयः शब्दः न्यू एनिमेशन किम् एतत् बालः गच्छति सर्गः अकारः मृदुव्यञ्जनं विसर्गस्य उकारादेशः स्टेप 2 उकारादेशः अस्तु उकार अस्ति अकार उकारयोः मध्ये ओकारः गुणसन्धिना बालो गच्छति बहु सम्यक् अस्तु भवान् कृपया एकवारं स्थानी निमित्तम् आदेशः आम् स्थानी इत्यादि अस्ति खलु बैक स्थानी इत्युक्ते अत्र
पश्यतु रामः अपि अस्ति खलु अत्र स्थानि विसर्गः एव स्थानी अस्ति स्थानि विसर्गस्य स्थाने उकारः आदेशः भवति यस्मिन् वर्णस्य यः वर्णः लुप्यते यः वर्णः पूर्वमासीत् परं न भवति सः एव स्थानी इति उच्यते अतः अत्र स्थानी विसर्गः आदेशः उकारः अनन्तरम् उकारः स्थानी अस्ति ओकारः आदेशः अस्ति ओकारः वा अकारः उकारयोः स्थाने अतः अकारः अपि स्थानी अस्ति उकारः अपि स्थानी अस्ति तयोः स्थाने ओकारः भवति रामो इति एकादेशः स्थानी द्वयम् अस्ति आदेशः तु एकः एव वर्णः अस्तु ओकारः अनन्तरं निमित्तम् इति किम् निमित्तम् इति अकारः अकारः कंडीशन किम् प्रीकण्डीशन्स् विसर्गस्य पूर्ववर्णः अकारः परवर्णः अपि अकारः तौ निमित्तौ एतौ निमित्तौ अकारः इति निमित्तौ निमित्तानि निमित्ते एते निमित्ते अकारः पश्यामः अग्रे महोदय अन्यः प्रश्नः तर्हि अस्मिन् सन्दर्भे उकारादेशसन्धिः एकादेशसन्धिः वा न उकारादेशसन्धि एकादेशः न किम् इत्युक्ते तत्र विसर्गस्य स्थाने अत्रैव इन् दिस् स्टेप् एकादेशः धन्यवादः in this step alone this ukaradesha sandhi nama asti they called it ukaradesha sandhi but there are many sandhis happening ukaradesha sandhi guna sandhi purva rupa sandhi correct sandhi trayam atra vartate किन्तु सरल अवबोधने उकारादेश सन्धिः इति अत्र उक्तमस्ति महोदय एकः प्रश्नः अस्ति साक्षात् सम्भाषणे अपि अस्य सन्धेः कार्यं भवति वा यथा रामः गच्छति वा रामो गच्छति साक्षात् सम्भाषणे अपि रामो गच्छति सम्भाषणम् is not anything special than writing तत्रापि रामो गच्छति एव रामः गच्छति इति वयं यदा वयं सरलस्तरे पठामः तथा तत्र रामः गच्छति इति अस्माभिः सर्वदा उक्तं किन्तु इदानीं रामो गच्छति इति वक्तव्यं रामो गच्छति सामीप्यमस्ति सामीप्यम् अतः रामो गच्छति संहिता पृच्छतु तत्र भवतः संस्कृतभारती वर्गे पृच्छतु किमिति सन्दीप सर्वे रामः गच्छति इति एव वदन्ति जानामि किन्तु अध्यापकं पृच्छतु किमिति सर्वे कार्यकर्तारः रामः गच्छति इति वदन्ति आम् रामः गच्छति इति एव सरलरीति भवति खलु तत्र सन्धिकार्यं so these days what we do is अत्र वयं तत्र WhatsApp मध्ये अपि वयं लिखामः तत्र सन्धिकार्यं वयं त्यक्त्वा लिखामः सन्धिकार्यं त्यक्त्वा so that initially comprehension
primary word comprehension. Ramah va, Ramaya va, Rame va, ityadi. So to understand that, anantaram Ramo gacchati ityadi likitum shaknumah. So I think you should check with your Samskrita Bharati and then get back. Kindergarten वर्गे रामः गच्छति इति वक्तुं शक्नोति. As we advance, we have to. Twinkle twinkle little star. So taraha. So it is not a grammatically correct sentence. Twinkle twinkle little star. सम्यक् अग्रे गच्छामः. एकः श्लोकः अपि अस्ति खलु रामो राजमणिः सदा विजयते. रामो राजमणि सदा विजयते. अनन्तरं रामं भजेऽहं. रामं रमेशं. रामं रमेशं. राम्यं रमेशं भजे रामायणं परत. रामेणाभिहिता निशाचरचमूः. रामाय तुभ्यं नमः. अनन्तरं रामाय तस्मै नमः. रामान् नास्ति परायणं. रामान् नास्ति परायणं. रामस्य दासोऽस्म्यहं. रामे चित्तलयः सदा भवतु मे. रामे चित्तलयः. ओ राम मामुद्धर. ओ राम मामुद्धर. सम्यक्. पुनः वदतु मोहिनी महोदय. Sorry. Where do I start? Sorry. पुनः पूर्णं वदतु. रामो राजमणि विराजते. रामो राजमणि सदा विजयते. रामं रमेशं भजे रामेणाभियतानि निशाचरचमो. रामाय नमः. रामान् नास्ति परायणं परतरं. रामस्य दासोऽस्म्यहम्. रामे चित्तलयः सदा भवतु मे. भो राम मामुद्धर. भो राम मामुद्धर. हैवर् महोदय जानाति वा भवान्? आं महोदय. वदतु एकवारं. रामो राजमणिः सदा विजयते. रामं रमेशं भजे रामेणाभिहता निशाचरचमूः. रामाय तस्मै नमः. रामान्नास्ति परायणं परतरं. रामस्य दासोऽस्म्यहं. रामे चित्तलयः सदा भवतु मे. भो राम मामुद्धर. सम्यक्. रामेणाभिहिता इति मन्ये अहं. विहता नास्ति, अभिहिता. रामशब्दस्य सर्वाः विभक्तिः अपि अत्र वर्तते. एकवचने. सम्यक्. अस्तु. एवमेव अत्र अस्तु. उदाहरणानि पश्यामः. भाग्य. कृष्णः प्लस अवति. कृष्ण विसर्गस्थाने उकारः आदेशः भवति. उकारादेशः. कृष्णो परतः पूर्वरूपसन्धिः अस्ति. अकार उकारयोः स्थाने ओकारः भवति. गुणसन्धि. परतः कृष्णो प्लस अवति. ओकारस्य पूर्वरूपसन्धि भवति. ओकार अकारयोः स्थाने ओकारादेशः भवति. ओकारस्य अकारस्य स्थाने अकारयोः स्थाने ओकारः भवति. सम्यक्. पूर्वरूपसन्धि. कृष्णोवति. कृष्णः रक्षति. अवति. कृष्णोवति. सम्यक्. भानुमहोदय. नन्दनः
हसति प्रथमं विसर्गस्य स्थाने उकारः भवति नन्दन उ हसति अनन्तरं नन्दने अन्तिमे नन्दनस्य शब्दस्य अन्ते अकारः भवति अकार उकारयोः स्थाने ओकारः भवति गुणसन्धिद्वारा तदनन्तरम् ओकारस्य ओकार अकारयोः स्थाने पूर्वरूपसन्धि आदेशः भवति अन्तिमे नन्दनो हसति इति रूपं भवति अन्तिमे पूर्वरूपसन्धिः कथम् अत्र हकारः अस्ति मृदुव्यञ्जनम् अस्ति हकारः आमामाम् अनन्तरं पूर्वरूपसन्धि अनन्तरं नन्दनो हसति इति रूपं धारयति पूर्वरूपसन्धिः अत्र निमित्तं किं पूर्वरूपसन्धि कर्तुं निमित्तं किं पूर्ववर्णः ओकारः परवर्णः अकारः अकारः एव व्यञ्जनं मास्तु हकारः इत्यादि मास्तु अकारः एव पूर्वरूपसन्धि happens only when the paravarnah is akarah अतः अत्र पूर्वरूपसन्धिः न वर्तते भोः अत्रैव ओकार अकारयोः स्थाने ओकारः भवति अत्र तु मृदुव्यञ्जनमस्ति हकारः मृदुव्यञ्जनमस्ति अतः उकारादेशः एव भवति अनन्तरं गुणसन्धिः भवति तदेव अन्तिम परिवर्तनम् सम्यक् सम्यक् क्षम्यतां मम मिस्टेक् मोहिनी हरिणः युज्य धावति विसर्गस्य स्थाने उकारः आदेशः भवति अकार उकार युज्य अकार पूर्ववर्णः उकार परवर्णः आदेशः ओकारः भवति हरिणो धावति ध इति मृदुव्यञ्जनम् अस्ति सो गुणसन्धि एव अस्ति हरिणो धावति सो पूर्वम् एक्चुअली वी शुड से लाइक दिस विसर्गस्य परवर्णः मृदुव्यञ्जनम् अस्ति अतः विसर्गस्य स्थाने उकारः भवति विसर्गस्य परवर्णः मृदुव्यञ्जनम् अस्ति that also is निमित्तम् if dha is not there you won't have ukara true so if harinaha is the last word in a sentence then you can't have ukara visarga has to be followed by mriduvyanjanam or akara in the examples we are studying avagatam va avagatam paravarnah akarah asti sorry पूर्ववर्णः विसर्गः अस्ति परवर्णः धकारः अस्ति विसर्गस्य पूर्ववर्णः अकारः अस्ति सो विसर्गस्य पूर्ववर्णः धकारः अत्र पश्यतु विसर्गस्य पूर्ववर्णः अकारः अस्ति विसर्गस्य परवर्णः मृदुव्यञ्जनम् अस्ति yes or no yes आम् सम्यक् अस्तु सजीव महोदय न श्रूयते नृपः ददाति अत्र विसर्गस्य पूर्ववर्णः अकारः विसर्गस्य परवर्णः दकारः अस्ति स्तः सो विसर्गस्य स्थाने उकारः भवति दकारः मृदुव्यञ्जनम् अस्ति दकारः मृदुव्यञ्जनम् अस्ति तत् कारण विसर्गस्य स्थाने उकारः आदेशः भवति ततः परं
अकारः उकारयोः स्थाने गुणसन्धिद्वारा ओकारः आदेशः भवति। फाइनली नृपो ददाति इति परिवर्तते। नृपो ददाति, सम्यक्, नृपो ददाति। अत्र किं लिखितमस्ति? रेफान्ताव्ययात् परस्य विसर्गस्य स्थाने उकारादेशः न भवति। Oh my God. Visarga of an avyaya originally ending in repa will not be converted to ukara. So atra antaha punaha iti. Avyaya. So antar punar iti, their original forms are antar and punar. So atra vishesha asti. Don't think this is visarga. This is really repa. This is really repa which is appearing as a visarga. So therefore atra repa eva bhavati iti antargatah punarapi iti. These are exceptions, Mahodaya? I mean, these are exceptions indeed, and that antaha, the repa is appearing as a visarga. The words are antar and punar, and so even though it is written with a visarga, it is antar and punar, and therefore antar gataha punar api. Like that it should. Punah punaha we say. Punah punaha we say, no? So there the repa becomes a visarga. So before something becomes a visarga, you have to lose a repa. And so that repa, श्रूयते वा? इदानीं श्रूयते, किञ्चित् क्लेशः आसीत्. अस्तु. So in these exceptions, that before the visarga came, there was a repa. Visargat purvam repaha iti asit tatra. The word itself is antar, word itself is punar. Therefore, you use the repa, don't use visarga. That is the exception here. It's an exception. Astu. Abhyasa. Sandeep Mahodaya. दीपः ज्वलति. क्षम्यतां. दीपः ज्वलति. दीपो ज्वलति. दीपो ज्वलति. ज इति मृदुव्यञ्जनम् अस्ति, अतः दीपो ज्वलति. भूयः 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 प्लस भूयः भूयो भूयः मृदुव्यञ्जनम् अस्ति. सुनीता. बालः हसति. बालो हसति. बालो हसति. वेंकटरामन् महोदय. पाठः भवति. पाठो भवति. तिस्रः. तृतीयं सम्यक्. पाठो भवति. अनन्तरं भाग्यः. रामः राजा. रामो राजा. रामो राजा. सम्यक्. रामो राजा वा कुत्र अस्ति? चतुर्थ. अन्ते. चतुर्थ. रामो राजा. भानु. नमः नमः नमो नमः. प्रथमं नमो नमः. गजः गच्छति. ग मृदुव्यञ्जनं. गजो गच्छति. द्वितीयं. तृतीयम् अस्तु वा? न, द्वितीयं.
अस्तु मोहिनी रामः जयति विसर्गस्य पर मृदुव्यञ्जनम् अस्ति रामो जयति द्वितीयं विसर्गस्य पूर्वमपि अकारः एव अस्ति विसर्गस्य पर एव because later on we will see बालः नास्तु बालाः गच्छन्ति the result is different so विसर्गस्य पूर्वम् अकारः विसर्गस्य परः मृदुव्यञ्जनम् अस्तु रामो जयति सम्यक् निमित्तद्वयम् अस्ति अत्र सम्यक् सजीव शिवः वन्त्यः विसर्गस्य पूर्ववर्णः अकारः विसर्गस्य परवर्णः वकारः मृदुव्यञ्जनम् अस्ति तत् कारणात् शिवो वन्द्यः तृतीयं संदीप महोदय विनोदः ददाति विसर्गात् परवर्णः मृदुव्यञ्जनम् अस्ति अतः विनोदो ददाति विसर्गात् पूर्वं अकारः अस्ति विसर्गात् पूर्वः अकारः अस्ति तदपि निमित्तम् अस्ति अतः विनोदो ददाति इति निष्पन्नम् शारदा कोर्तः का प्रथमः का अर्थः काः अर्थः वा न न न न कः अर्थः चतुर्थः तृतीयं वा न चतुर्थमेव कः अर्थः अस्तु सुनीता गजोग्रतः गजः अग्रतः प्रथम वेंकटरामन महोदय सो ब्रवीत सः अब्रवीत प्रथमं सः अब्रवीत् इत्युक्ते किं सः अब्रवीत् इत्युक्ते अर्थः किं वाक्यस्य सः अब्रवीत he told सः अवदत् आज्ञा भवतो दृष्टं भवतः प्लस अदृष्टं प्रथमं भवतः दृष्टं अनु कः अत्र द्वितीयं वृद्धोऽहं वृद्धः अहं द्वितीयं वृद्धः अहं मोहिनी तोग्रजः सः अग्रजः द्वितीयं सजीव इतोपि इतः अपि तृतीयं संदीप तोहं सः अधिक अहं तृतीयं सः अहं शारदा ततोपि ततः अपि चतुर्थं ततः अपि अस्तु सुनीता अभयं सर्वभूतेभ्यः दत्वा यश्चरते मुनिः सर्वभूतेभ्यः दत्वा विसर्गस्य पूर्ववर्णः पूर्ववर्णः अकारः भवति
परवर्णः मृदुव्यञ्जनं दकार भवति ततः सर्वभूतेभ्यो दत्वा सर्वभूतेभ्यो दत्वा टु द्वितीय अग्रे वेङ्कटरामन् महोदय सर्वभूतेभ्यः न तस्यापि सर्वभूतेभ्यः न भयम् अनन्तरं किञ्चित् न दृश्यते सर्वभूतेभ्यः भूतेभ्यो न भयं तृतीयं सर्वभूतेभ्यो न भयं विद्यते क्वचित् तस्यापि सर्वभूतेभ्यो न भयं अस्तु अग्रे भाग्य निर्वनः वध्यते व्याघ्रः निर्व्याघ्रं निर्वनो व्यधते प्रथम निर्वनो वध्यते निर्वनो वध्यते प्रथमं निर्वनो वध्यते भानु व्याघ्रः निर्वाघ्रं व्याघ्रो निर्व्याघ्रं तृतीयं व्याघ्रो निर्व्याघ्रम् व्याघ्रः वनं व्याघ्रो वनं तस्मात् पठतु तस्मात् व्याघ्रः वनं रक्षेत् वनं व्याघ्रं न पालयेत् व्याघ्रो वनं प्रथमं व्याघ्रो वनं सम्यक् महोदय तस्य श्लोकस्य अर्थः कः श्लोकस्य अर्थः कः तस्मात् व्याघ्रः वनं रक्षेत् वनं व्याघ्रं च पालयेत् प्रायः निर्वनो वध्यते व्याघ्रो निर्व्याघ्रं छिद्यते वनं चिन्तनीयं भोः निर्वनो वध्यते व्याघ्रः व्याघ्रः वध्यते निर्वनः without a forest the tiger gets killed व्याघ्रः वध्यते tiger is killed correct कर्मणि प्रयोगः निर्वनः व्याघ्रः the tiger which is without a forest gets killed निर्व्याघ्रं छिद्यते वनं There's no forest without a tiger. Forest is destroyed by people like us if there is no tiger. तस्मात् व्याघ्रः वनं रक्षेत् वनं व्याघ्रं च पालयेत्. Usually they protect themselves. Forest will take care of it. अत्र किम् अभयं सर्वभूतेभ्यः दत्वा यः चरते मुनिः सर्वभूतेभ्यः अभयं दत्वा सर्वभूतेभ्यः अभयं तत्र एक विशेषः अस्ति अत्र सन्न्यासमन्त्रः अस्ति सन्न्यासमन्त्रः यदा यदा पुरुषः वा स्वामी सन्यासी भवति सन्यासिनी भवति तदा सन्यासमन्त्रः एकः अस्ति सर्वभूतेभ्यः अभयमन्त्रः मत् कारणात् कोऽपि अत्र जगति भयम् अनुभवितुं न अर्हति nobody has to fear from me there is no reason you must fear from me I become a non-competitor sarvabhutebhyah abhayam so also other way also sarvabhutebhyah ahamapi na bhayam anubhavami I am also not afraid of anything or anybody this is the sannyasa mantra most amazing atra pashyamah kim iti
अभयं सर्वभूतेभ्यः दत्वा दत्वा तस्यापि यः मुनिः चरते तस्यापि सर्वभूतेभ्यः न भयं विद्यते क्वचित्. So what is the meaning? अत्र अभयं दत्वा, so सर्वभूतेभ्यः अत्र चतुर्थी विभक्ति अस्ति. चतुर्थी, to all beings in this world, having given fearlessness, this Muni, what happens? For him also, Panchami, Sarvabhutebhya, Panchami. From all the beings, there is no fear. There is not a dash of fear. Correct? Avagatam va idane? Because it's Dattva, you have Chaturthi Vibhakti in the first one. Abhayam Dattva. Munihi Dattva. Munihi gave. So therefore this has to be gave to somebody. So this has to be Chaturthi. Atra Bhayam. Sarvabhutebhyah Bhayam. Tasya Bhayam. Kasya Bhayam? Munehe Bhayam. Tasya Bhayam. Na Vidyate. And so this has to be Pancham. Fear from all beings. Pancham. Astu. So we should actually say Sarvebhyo Namo Namo. Sarvebhyo Namo Namah. Satyam. Sarvebhyo Namo Namah. Sarvebhyo Namo. Om Shri Gurubhyo Namah. Gurubhyo Namah. Gurubhyo Namah. Gurubhya Namah. Sarvebhyo Namamsi ityadi. Agre gachamah atra. इदानीं पश्यतु लोपसन्धिः इति अस्ति. लोपसन्धिः अत्र वयं दृष्टवन्तः विसर्गस्य पूर्ववर्णः अकारः परवर्णः अकारः इति दृष्टवन्तः. शिवः अहं परवर्णः अकारः आसीत् खलु तत्र परवर्णः अकारः. अत्र पश्यतु अत्र परवर्णः अन्ये स्वराः अकारः विहाय अन्ये स्वराः आ इ ई उ उ इत्यादि स्वराः अन्ये स्वराः. ऋकारः ऋकारः अपि दृश्यते. सम्यक्. अत्र ल इति कथं लिखितव्यम्? अर्जुन उवाच अर्जुन उवाच. अस्तु. अन्ये स्वराः इत्युक्ते किम्? रहित आरहित अकारं विहाय अन्ये स्वराः. यदि परवर्णः एवम् अस्ति अकारं विहाय अन्ये स्वराः, पूर्ववर्णः तु अकारः अस्ति, तथा किं भवति? अर्जुनः उवाच. अर्जुनः उवाच. जानन्ति वा कुत्रापि श्रुतं वा एतत्? कुत्र श्रुतं? भगवद्गीतायां प्रसिद्धः वाक्यः अस्ति. अर्जुन उवाच इति कः वदति? सञ्जयः. संजय उवाच. अर्जुनः उवाच इति संजय उवाच. संजय उवाच इति कः वदति?
व्यास उवाच सजीव वदतु सजीवः वदतु व्यास उवाच Yes. सजीव सजीव उवाच अर्जुन उवाच इति संजय उवाच इति व्यास उवाच इति संजीव उवाच सजीव उवाच विष्णुसहस्रनामे अपि अर्जुन उवाच इति विष्णुसहस्रनामे अपि पद्मपत्र विशालाक्ष पद्मनाभ आम् सुहृदानाम् अनुरक्तानां त्राता सत्यम् अस्तु अत्र विसर्गस्य पूर्ववर्णः कः अकारः परवर्णः उकारः अकारः नास्ति उकारः एव अस्ति तत्र किं तत्र विसर्गस्य लोपः भवति विसर्गस्य लोपः you drop the visarga विसर्गस्य लोपः किमत्र अर्जुन उवाच लोपसन्धिः पश्यामः अत्र पश्यतु when a visarga is preceded by a hrasva akara and is followed by a vowel except hrasva akara it is deleted hrasvat akarat parasya visargasya visargah asti tasya पूर्वं hrasva akara asti तस्य विसर्गस्य किं भवति अकारं वर्जयित्वा अन्येषु स्वरेषु परेषु लोपः भवति इत्युक्ते किम् अन्येषु स्वरेषु परेषु इत्युक्ते किम् यदि विसर्गस्य परः अन्यः स्वरः अस्ति इत्युक्ते अकारं वर्जयित्वा अन्यः स्वरः everything except asavarnah. So when the visarga is followed by any vowel except akara and it is preceded by a hrasva akara like before, like in the sense the Shiva is also hrasva akara, then you have the following lopasandhi lopaha bhavati visargasya lopaha sevakaha iti visargah asti visargasya पूर्ववर्णः अकारः विसर्गस्य परवर्णः इकारः अकारः नास्ति अतः अत्र दोषः अस्ति इकारः अनन्तरं विसर्गस्य स्थाने विसर्गस्य लोपः भवति विसर्गस्य स्थाने लोपः सेवक इति एवमेव सुधीशः एति विसर्गस्य पूर्वम् अकारः विसर्गस्य परः एकारः विसर्गस्य लोपः भवति सुधीश एति एवमेव विसर्गस्य पूर्वे पूर्ववर्णः उकारः भवेत् उदाहरण गुरुः उवाच लोपसन्धि न भवति लोपसन्धि न भवति right in that those न भवति लोपसन्धि न विसर्गस्य स्थाने रेफा भवति गुरुरुवाच गुरुरुवाच we'll see that later भाग्य मैत्रेयः प्लस इच्छति विसर्गस्य पूर्ववर्णः अकारः परवर्णः इकारः तत्कारणात् विसर्गः लोपः भवति
मैत्रेय इच्छति. मैत्रेय इच्छति. सम्यक् भानु. महोदय एकः प्रश्नम् अस्ति. मैत्रेय इच्छति, ततः परमपि अन्याः सन्धिः तत्र प्रश्नः एवम् अस्ति. अनन्तरमपि सन्धि भवितुम् अर्हति खलु. भवितुम् अर्हति. अकारः अस्ति, अत्र इकारः अस्ति. अकार इकारयोः मध्ये सन्धिः भवति खलु. गुणसन्धि. मैत्रेयेच्छति. सो किन्तु यदा यदा लोपसन्धि भवति तदनन्तरं किमपि सन्धिः भवितुं न अर्हति. न अर्हति. No other sandhi can follow after a lopa sandhi. So you can't combine akara and ikara after the lopa of a visarga. So it will remain as Maitreya Ichchati. महोदय वयं स्वरसन्धेः विषये अपि शाकल्यस्य लोपः इति एकं दृष्टवन्तः. तत्रापि सन्धेः परम् अन्यः कार्यं भवितुं नार्हति. दृष्टवन्तः खलु. लोपः शाकल्यस्य इति. So do you all remember that? यान्तादेश वान्तादेश सन्धि. आम् आम् आम्. बालकौ आगच्छतः. बालकौ आगच्छतः. Two boys are coming. तत्र किं भवति हैवद् महोदय? यान्तवान्तादेशसन्धेः कारणात् औ आ इत्यनयोः स्थाने आव इति आगच्छति. अतः बालकावागच्छति इति रूपम्. बालकावागच्छति. आगच्छतः. आगच्छतः. क्षम्यताम्. आगच्छतः. इदानीं किं? बालकावागच्छतः लिखामः वयं. बालकौ आगच्छतः. बालका प्लस आगच्छतः. औ will become आव खलु. So कावागच्छतः. बालकावागच्छतः. अनन्तरं किं भवति हैवद् महोदय? बालकाव तत्र बालका इति तिष्ठति. Boy drop, right? बकार लोपः भवति. बालकावागच्छतः. So that is the final form. Alternate form is बालका. वकारस्य लोपः भवति. वकारस्य लोपः भवति. बालका आगच्छतः. बालका आगच्छतः. बालका आगच्छतः. What is the connection between बालका आगच्छतः and बालकौ आगच्छतः? So balaka agachatah, if you see, they have to make a guess. Okay, this is Dvitiya Vibhakti, I mean Dvivachanam asti. Therefore, this must have been balakau, and therefore yanta desha vanta desha sandhi has happened. And then Lo Shakalya Maharshi has come and then removed the vakara. We have to infer from all this. As to why he said all this, what is the connection? Why this thing came up? लोपसन्धि सन्धेः परं किमपि सन्धेः प्रयुक्तुं न अर्हति. Atra same thing here. Here what sandhi can come? Balaka agachatah. What other sandhi can come? Savarna dirgha sandhi. Savarna dirgha sandhi bhavitum na arhati. That is the thing. Samyak. Agre kaha vaktum ichchati.
शाकल्यस्य लोपः सन्धि विषये एकः प्रश्नः अस्ति महोदय। विकल्पेन निश्चयेन विकल्पेन भवति लोपशाकल्यस्य विकल्पेन बालकौ बालकावागच्छतः अथवा बालका आगच्छतः तत्र विकल्पः अस्ति। You can or need not apply लोपशाकल्यस्य सूत्रम्। अग्रे कः मोहिनी वा? Did Hayvat Mahoday say do already? Hayvat Mahoday वदतु। बालः उत्तिष्ठति विसर्गे परे उकारः अस्ति विसर्गस्य पूर्वम् अकारः अतः लोपः बाल उत्तिष्ठति। बाल उत्तिष्ठति। मोहिनी रामः आगच्छति विसर्गस्य पूर्व अकारः भवति परः आकारः भवति तत् कारणेन विसर्गस्य लोपः भवति राम आगच्छति। राम आगच्छति। किमर्थम् एतत् शिवोऽहं सन्धिः नास्ति अत्र? शिवोऽहं has to be this is शिवोऽहं for शिवोऽहं अकारः विसर्गस्य पूर्व अकारः विसर्गस्य परः आकारः भवति। आकारः ह्रस्व आकारः ओके आकारः अत्र आकारः भवति दीर्घ आकारः। सम्यक् सम्यक् सजी महोदय। कृष्णः एति विसर्गस्य पूर्ववर्णः अकारः परवर्णः एकारः अस्ति तत्कारणात् लोपसन्धि भवति कृष्ण एति। कृष्ण एति सन्धि ग्रामः औत्तरेयः विसर्गात् पूर्वः अकारः विसर्गात् परम् औकारः अतः विसर्गस्य लोपः भवति ग्राम औत्तरेयः। ग्राम औत्तरेयः तद्धितप्रत्ययः औत्तरेयः अनन्तरं अत्र पश्यतु परस्य विसर्गस्य परे मृदुव्यञ्जने च परे there is some noise you can mute yourself मृदुव्यञ्जने च परे लोपः भवति। सो लोपसन्धिः पश्यतु अत्र लोपसन्धिः आकारः गुणाः गुणेषु इति अस्ति अत्र गुणाः गुणेषु। अत्र आकारः विसर्गस्य परवर्णः किम् आकारः अनन्तरं विसर्गस्य परवर्णः स्वरः कोऽपि स्वरः अस्ति वा मृदुव्यञ्जनम् अस्ति वा तदा किं भवति तदापि विसर्गस्य लोपः भवति। विसर्गस्य लोपः विसर्गस्य लोपः गुणा गुणेषु गुणा गुणेषु अत्र पश्यतु अत्रापि उदाहरणमस्ति बालाः अत्र अत्र किमस्ति विसर्गः अस्ति विसर्गस्य पूर्ववर्णः आकारः न तु ह्रस्व आकारः अत्र दीर्घ आकारः अस्ति दीर्घ आकारः वेरी स्पेसिफिक रूल्स दीर्घ आकारः परवर्णः कोऽपि स्वरः आ वा इ वा उ वा औ वा किमपि अकारः अतः तत्र विसर्गस्य लोपः भूत्वा बाला अत्र इति अवशिष्यते।
बाला अत्र ताः आगच्छन्ति ताः सा ते ताः आगच्छन्ति ताः महिलाः आगच्छन्ति पश्यतु अत्र विसर्गस्य पूर्वः वर्णः आकारः विसर्गस्य परवर्णः स्वरः आकारः स्वरः विसर्गस्य लोपः भूत्वा ता आगच्छन्ति विसर्गस्य लोपः अभवत् व्याघ्राः गर्जन्ति विसर्गस्य पूर्वम् आकारः विसर्गस्य परः वा परवर्णः मृदुव्यञ्जनं सॉफ्ट कॉन्सोनेंट गर्जन्ति अतः तत्रापि विसर्गस्य लोपः भवति व्याघ्रा गर्जन्ति व्याघ्राः गर्जन्ति एवमेव अत्र पंडिताः राजन्ते पादपाः वर्धन्ते अत्र विसर्गस्य पूर्वम् आकारः पश्यतु पूर्वम् आकारः एव लताः पादपाः पंडिताः ताः वृद्धाः इति विसर्गस्य पूर्ववर्णः आकारः विसर्गस्य परवर्णः मृदुव्यञ्जनं र व ग य मृदुव्यञ्जनं ए स्वरः कोऽपि स्वरः लताः एधन्ते लता एधन्ते ताः गच्छन्ति वृद्धाः यान्ति इत्युक्ते किं यान्ति गच्छन्ति वृद्धा यान्ति इति अत्र लोपसन्धिः अस्ति विसर्गलोपे कृते यदि विसर्गलोपः भवति तदा स्वरसन्धयः न भवन्ति एतत्तु अस्माभिः चर्चा कृता विसर्गलोपसन्धि अनन्तरं किमपि सन्धि न भवति एकनिमिषं सचिव महोदय पास् करोति वा एकनिमिषम् एकम् अभ्यासं कृत्वा समापयामः अस्तु भाग्यम् बालकाः आनन्देन क्रीडन्ति विसर्गः पूर्ववर्णः आकारः अस्ति विसर्गात् परस्वरः अपि आकारः अस्ति ततः विसर्गस्य लोपः भवति बालका आनन्देन क्रीडन्ति चतुर्थी कोकिलाः अगायन् कोकिला अगायन् तृतीयं कोकिला अगायन् शिक्षकाः अत्र लोपः शिक्षका अत्र प्रथमं शिक्षका अत्र मोहिनी सेवकाः उद्यानं गच्छन्ति सेवका उद्यानं गच्छन्ति तृतीयं सम्यक् छात्राः अस्मिन् लोपसन्धि छात्रा अस्मिन् द्वितीयं बालिकाः अनृत्यन् लोपः भवति बालिका अनृत्यन् द्वितीयं बालका नृत्यं मेघाः आकाशे सन्ति मेघा आकाशे सन्ति प्रथमं मेघा आकाशे प्रथमं சொல்லியாச்சு
सुनीता पक्षिणः उड्डयन्ते पक्षिणा उड्डयन्ते विसर्गलोपः भवति पक्षिणा उड्डयन्ते द्वितीयम् अत्र विसर्गस्य पूर्ववर्णः कः पूर्ववर्णः अकारः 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 नास्ति So the first rule. पक्षिण उड्डयन्ते पक्षिण उड्डयन्ते वेंकटरामन् महोदय प्रेक्षकाः अपश्यन् विसर्गस्य आकारः भवति अतः लोपसन्धि विसर्गलोपः भवति तथा प्रेक्षका अपश्यन् द्वितीयं वा द्वितीयं अपश्य तृतीयं चतुर्थ भाग्य कर्मकराः गच्छन्ति कर्मकरा गच्छन्ति सम्यक् सम्यक् अस्तु अद्य विसर्गसन्धिः इति पाठः अस्माभिः पठितः अंशद्वयं तत्र प्रथमं किं प्रथमम् उकारादेशसन्धिः उकारादेशः यत्र विसर्गस्य पूर्ववर्णः अकारः अस्ति विसर्गस्य परवर्णः अपि अकारः अस्ति यथा शिवः अहं तत्र शिवोऽहम् इति तत्र उकारादेशः भवति अनन्तरं गुणसन्धिः भवति अनन्तरं पूर्वरूपसन्धिः भवति शिवोऽहम् इति अनन्तरं किं नमो नमः पूर्ववर्णः अकारः अस्ति विसर्गस्य परवर्णः मृदुव्यञ्जनम् अस्ति तथापि उकारादेशः भवति तदेव अन्तिमरूपं यथा रामः गच्छति वनं रामो गच्छति वनम् इति अकार उकारयोः मेलने गुणसन्धिः भवति अस्तु उकारादेशसन्धिः अनन्तरं लोपसन्धिः पूर्ववर्णः अकारः विसर्गस्य पूर्ववर्णः अकारः विसर्गस्य परवर्णः अकारं विहाय अन्ये स्वराः सन्ति तदा किं भवति तदा लोपः भवति विसर्गस्य लोपः भवति अतः किं लोपसन्धि बालः आगच्छति अवगतं वा अवगतम् अनन्तरं किं तथैव यदा पूर्ववर्णः आकारः अस्ति परवर्णः कोऽपि स्वरः मृदुव्यञ्जनं वा भवति तथा विसर्गस्य लोपः भवति सम्यक् तदा उदाहरणं किं बालाः आगच्छन्ति पंडिताः आगच्छन्ति मम गृहम् इदानीं पंडिताः आगतवन्तः अतः पंडिताः आगतवन्तः पंडिता आगतवन्तः इदानीम् अत्र मम पित्रा श्राद्धकार्यं करणीयम् अतः वयं समापयामः समयः अपि अभवत् प्रश्नाः सन्ति चेत् समूहे वाट्साप् समूहे अपि प्रष्टुं शक्नोति अस्तु समापयामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरिः ॐ गुरुभ्यो नमः हरिः ॐ धन्यवादः पश्यामः धन्यवादः
पुनर्मिलामः।